निश्चितकैतवोत्तर परं वेद्यं वक्तुं रापत्र्योन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः रुट्रोटपितक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। ॐ स्वस्त्यस्तु समस्तजगताम् अशेषतं मङ्गलानि भवन्तु। सम्यक् श्लोकैकश्रवणपठनमात्रेण कलिकृताखिलामलो मलापनोदनपटुतरे श्रीमद्भागवते महापुराणे अद्य कथानुवादः। हरये नमः। श्रीकृष्णार्पणमस्तु। इदानीं कः श्लोकः? महतस्तु विकुर्वाणात् रजःसत्त्वोपबृंहितात् तमप्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः इति अभूत्। अभूत् ततश्चतुर्विंशः अपि अभूत् तमसात् पञ्चविंशः अभूत् अपि तत्र षड्विंशः प्रायः प्रारभ्यते। नभसोऽपि विकुर्वाण अभूत् स्पर्शगुणोऽनिल। आमां तत्र पञ्चमहाभूत इत्यादि विषयाः। तामसादपि भूतादेर् विकुर्वाणादभून्नभः तस्य मात्रागुणशब्दो लिङ्गं यद्दृश्य द्रष्टृदृश्ययोः अभूत्। नभसोत विकुर्वाणादभूत् स्पर्शगुणो अनिलः परान्वयात् शब्दवांश्च प्राण ओजः सहोबलम् इति वर्तते। आकाशाद्वायुः इति वर्तते श्रुतिः। अतः अत्र उच्यते नभसः अथ विकुर्वाणात् आकाशात् सकाशात् वायुः समुत्पन्नः अपि च स्पर्शगुणः तत्र समुत्पन्नः। आकाशात् यतः वायुः समुत्पन्नः अतः आकाशगुणः यः शब्दः वर्तते स तु शब्दः वायौ अपि वर्तते। अतः तार्किकैः किमुच्यते? वायौ शब्दः नास्ति इति केवलं स्पर्शगुणः वायौ वर्तते इति तार्किकाणाम् अभिप्रायः। वैशेषिकाः एवं वदन्ति, परन्तु अस्माकं वेदान्ते तथा नास्ति। भागवते किमुच्यते इति चेत् आकाशेन वायोः समुत्पत्तिर्वर्तते, अतः आकाशगुणः शब्दः यः वर्तते सः वायौ अपि वर्तते एव इति ज्ञातव्यम्। अपि च तत्र वायुः वर्तते किल, तस्य अभिमानी भवति मुख्यप्राणः। स एव सर्वेषां जीवानां क्रियायाः मूलं कारणम्। अस्माकं चेष्टायाः मूलं कारणं कः? मुख्यप्राणः। सः स एव अत्यन्तं सामर्थ्यवान् वर्तते। अतः देवान् अपि सः जेतुं शक्तः। तं वायुं यः कोऽपि यत्किमपि कर्तुं देवः यः कोऽपि देवः नैव शक्तः। सः स्वेच्छया एतत्सर्वं कार्यं करोति। भगवदनुग्रहेण भगवदिच्छया अन्येषाम् इच्छया न, स्वेच्छया भगवदिच्छया सः कार्यं करोति इति एतदुच्यते। नभसोत विकुर्वाणात् अभूत् स्पर्शगुणो अनिलः इति परान्वयाच्छब्दवांश्च प्राणवोजः सहोबलम् इति वर्तते। अस्य शब्दशः एवम् अर्थः वर्तते। कः शब्दशः कः अर्थः भवति इति चेत् नभसोत विकुर्वाणात् अभूत् स्पर्शगुणोऽनिलः सर्वचेष्ट
चेष्टयितृत्वात् प्राणो अभिभवशक्तितः ओजस्त्वनभिभाव्यत्वात् सहश्च स्वेच्छया कृतेः बलं विधारकत्वाच्च विधृतिर्वायुरुच्यते इति भारते उक्तम्। अतः प्राणः इत्यस्य अर्थः कः? सर्वेषां शारीरकक्रियाणां कृते अयमेव प्रेरकः भवति। अन्येषां पराभवनसामर्थ्यमपि सामर्थ्यं यदस्ति तद् ओजोगुणः इति उच्यते। अन्यैः अयं जेतुं नैव शक्तः, अतः सहोगुणः इति अस्य उच्यते। स्वेच्छया कार्यं करोति, सामर्थ्यं वर्तते, अतएव बलवान् इति उच्यते इति महाभारते उक्तम्। सर्वचेष्टयितृत्वात् प्राणः, अस्य प्राणः इति नामधेयम्। प्रकर्षेण अनयति, चेष्टयति, सर्वचेष्टृत्वं तत्र वर्तते, अतः प्राण इति तस्य नामधेयम्। अभिभवशक्तितः ओजः इति उच्यते। ओजो नाम कः इति चेत् सर्वेषां पराभव सामर्थ्यम् अस्मिन् वर्तते इति कारणतः ओजः तस्मिन् वर्तते। ओजस्तु अनभिभाव्यत्वात् सहश्च, अन्यैः अभिभवितुम् अयं न योग्यः न शक्तः, अन्ये येनम् अभिभवितुं न शक्ताः सन्ति, अतः अनभिभाव्यत्वात् अयं सहः इति उच्यते। अनन्तरं स्वेच्छया कृतेः बलं विधारकत्वाच्च, अपि च स्वेच्छया स्वकीय इच्छया करणसामर्थ्यं तस्य वर्तते इति दृष्ट्या बलम् इति उक्तम्। विधृतिः वायुः उच्यते इति भारते उक्तम्। नभसोत विकुर्वाणात् अभूत्स्पर्शगुणो निलः इति एतत् सर्वम् उक्तम्। अत्र शब्दार्थस्तु एवं भवति, यद्यावश्यकं चेत् एतदपि वक्तुं शक्यते। वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् इति वर्तते। नवसोत विकुर्वाणात् अभूत् स्पर्शगुणोऽनिलः परान्वयात् शब्दवांश्च प्राण ओजस्सो बलम् इति भागवते उक्तम्। एतदेव कुत्र उच्यते? श्रुतौ एवम् उच्यते। कुत्र उच्यते? ओम मन्युसूक्ते उच्यते। मन्युसूक्तम् इति वर्तते। मन्युसूक्ते एतदुच्यते। यस्ते मन्यो वीदद्वज्रसायकसः, यस्ते मन्यो वीदद्वज्रसायकः सह ओजः पुष्यति विश्वमानसक। सः ओजः इति तत्र उक्तं। तदेव अत्र भागवते उच्यते। ओजः सहः बलं प्राणः इति वायोः वर्तते इति अत्र लिखितं। तस्य आकाशस्य मात्रागुणः पंचेन्द्रियैः मेयत्वात् मात्रागुणः शब्दः अभूत्। अनन्तरं तस्मान् नभोपि अभूत्। उत्पत्तिविशेषः अत्र ज्ञातव्यः। एवं तत्प्रयोजनम् आह लिङ्गम् इति। नभसोत विकुर्वाणात् अभूत्स्पर्शगुणोऽनिलः। लिङ्गं कुत्र वर्तते? लिङ्गं प्राण इति। सर्वचेष्टयितृत्वात् प्राणः, अभिभवशक्तित्वात् ओजः, अवष्टम्बकशक्तेर्वा एवं अनभिभाव्यत्वात् सहः इत्युच्यते। स्वेच्छाकरणशक्तिस्वरूपत्वात् बलं तदुक्तं। सर्वचेष्टयितृत्वात् प्राणो अभिभवशक्तितः ओजस्तु इत्यादि। ओजो अवष्टम्ब बलयोः इति यादवकोशे वर्तते। यादवः इति कश्चन कोशः वर्तते। यादवकोशे एतत् लिखितं। किं लिखितम्? ओजो अवष्टम्बबलयोः इति। ओजो नाम अवष्टम्बबलयोः इत्यर्थः। अतः यादवकोशे लिखितम्। अपि च
वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्श शब्दवत् इति उच्यते। कालकर्म स्वभावतः विकुर्वाणात् वायोः तेजः उदपद्यत, अर्थात तेजः उत्पन्नम अभूत इत्यर्थः। अर्थात वायोः सकाशात् तेजसः उत्पत्तिः एतदेव श्रुतौ उक्तं। तैत्तरीय श्रुतौ आकाशात् वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी, पृथिव्याम् ओषधयः, ओषधीभ्योऽन्नम्, अन्नात् पुरुषः इत्येवं क्रमेण तत्र उक्तं। तदेव अत्रापि उच्यते। वायोरपि विकुर्वाणात् कालकर्म स्वभावतः वायोः तेजः उदपद्यत, अर्थात् उत्पन्नम् अभूत् इत्यर्थः। तेजः स्वतः, तेजः इत्यस्य अर्थः कः? तेजः वै रूपवत्, तेजो वै रूपवत्, अर्थात् तेजो नाम स्वतः रूपवत् तेजः कारण अनुस्यूतत्वात् स्पर्शादि गुणवत्। अपि च कारणे यत् यः गुणः वर्तते तत्कार्ये पुनः अनुगच्छति। अतः वायुमध्ये वायौ स्पर्शगुणः आसीत्, स च स्पर्शगुणः तेजसि इदानीं समागतः। शब्दगुणः वायौ वर्तते, एवञ्च शब्दोऽपि गुणः तेजसि वर्तते, अपि च स्पर्शगुणोऽपि तेजसि वर्तते। उपाधिवशात् स्पर्शादिगुणवत्वं न स्वतः इति वैशेषिककल्पितं स्वकपोलकल्पितम् इति दर्शितं वा? ज्ञातं वा? उपाधिवशात् स्पर्शादिगुणवत्वम् उपाधिवशात् भवति, न स्वतः वर्तते इति वैशेषिकैः कल्पितं वर्तते। तत् स्वकपोलकल्पितं तैः दर्शितं। परन्तु श्रुतिषु किमुच्यते? वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै, तेजसि रूपं वर्तते स्पर्शशब्दवत् इति लिखितं। स्पर्शगुणोऽपि वर्तते, शब्दगुणोऽपि वर्तते। कुत्र? तेजसि। परन्तु अनुष्णाशीतस्पर्शवत् तेजः, अनुष्णाशीतस्पर्शवत् किम् उष्णस्पर्शवत् तेजः इति तर्कशास्त्रे उक्तं। केवलम् उष्णस्पर्शः तेजसि वर्तते इति स्पर्शादिगुणवत्वम् उक्तं। तदपि उपाधिवशात् स्पर्शादिगुणवत्वं वर्तते इति तेजसि इति तार्किकैः स्वकपोलकल्पितम् एव, तस्य किमपि प्रमाणं नास्ति। अतः तर्कशास्त्रे एवम् उक्तम्। अत्र कुतः उच्यते इति न स्पष्टव्यम्। अस्माभिः यदुच्यते तस्य श्रुतिः प्रमाणं भवति, वैशेषिकैः यदुच्यते तस्य किमपि प्रमाणं मूलं प्रमाणं नास्ति, स्वकपोलकल्पितमेव। अतः स्वकपोलकल्पितत्वात् तत् मिथ्या। अनन्तरं तेजस्सस्तु विकुर्वाणात् आसीदम्बोरसात्मकम्, अनन्तरं विकुर्वाणात् तेजसः इत्यादौ कालकर्मस्वभावतः इत्येतत् अनुवर्तनीयम्। कालकर्मस्वभावतः तेजसः परिणामेन किं भवति? तेजसः अम्बः, रसात्मकम् अम्बः, जलम् उत्पन्नम्। आकाशाद् वायुः, वायोरग्निः, अग्नेः आपः इति श्रुतौ उक्तम्। अग्निसकाशात् जलस्य उत्पत्तिः इति उच्यते। तत्र रसात्मकम् इति कुतः इति चेत् रसगुणः आत्मा स्वरूपं यस्य तत् रसात्मकम्। रसः इति गुणः तस्य स्वरूपं भवति जलस्य। जले रसः वर्तते, मधुररसः वर्तते जले, जले माधुर्यमेव इति तर्कशास्त्रे उक्तं। जले मधुररसः वर्तते इति दृष्ट्या रसात्मकम् अम्बः इति अत्र उक्तम्। रसगुणोत्पत्तिपूर्वकम्, रसगुण उत्पत्तिपूर्वकम् अपि च अस्माकं मते किं तत्र जलेपि रूपं वर्तते, स्पर्शः वर्तते, शब्दोऽपि वर्तते, गुणः।
परन्तु तार्किकैः किमुच्यते? शीतस्पर्शवत्यः आपः इति केवलं शीतस्पर्शगुणवान् गुणवत् जलम् इत्येव उच्यते। अस्माभिः तथा नोच्यते। आकाशे विद्यमानः शब्दः, वायोर्विद्यमानः स्पर्शः, तेजसि विद्यमानः उष्णस्पर्शः, एतत् सर्वमपि पुनः अत्र जलेपि एते गुणाः सन्ति। यतः कारणे विद्यमानाः गुणाः कार्यं प्रति समागमिष्यन्ति इति वर्तते। सर्वे गुणाः कुत्र वर्तन्ते? एवं चेत् पृथिव्यां विशिष्यन्ते इति विशेषः पृथिवी इति उच्यते। तदेव उच्यते विशेषस्तु विकुर्वाणात् अम्बसो गन्धवान् अभूत्। विशेषस्तु विशेषः पृथिवी, तत्र गन्धवान् इति गन्धतन्मात्राख्यगुणः उत्पत्तिपूर्वकं, गन्ध इति गुणः तत्र समुत्पन्नः, तत्रैव पृथिवी अपि समुत्पन्ना इत्युच्यते। सर्वे गुणाः पृथिव्यां विशिष्यन्ते इति विशेषः पृथिवी इति उक्तं। विशेषः इत्येव अत्र लिखितं। विशेषस्तु विकुर्वाणात् अम्बसः गन्धवान् अभूत्। अत्र अन्वयः कथम्? अम्बसः विकुर्वाणात् विशेषः गन्धवान् अभूत् इति अन्वयः। विशेषः इति कुतः उक्तं? पृथिवी इति वक्तव्यं किल इति चेत् विशेषो नाम तदेव। सर्वे गुणाः पृथिव्यां विशिष्यन्ते इति पृथिव्याः अपरं नामधेयं विशेषः इत्येव। अतः अम्बसः विकुर्वाणात्, अम्बसः विकुर्वाणात् किं जातम् इति चेत् विशेषः जातः। तत्र गन्धवान् अभूत्, गन्धरूपगुणोऽपि तत्र समुत्पन्नः इत्यर्थः। परान्वयात्, परान्वयात् अर्थात् कारणसंसर्गात् इत्यर्थः। परान्वयात् रसस्पर्शरूपशब्दगुणान्वितः। एवञ्च पृथिवी कथं वर्तते इति चेत् परान्वयात् अर्थात् कारणसंसर्गात् इत्यर्थः। पूर्वं पृथिव्याः कारणं किं? जलं। जले स्पर्शगुणः वर्तते। जलस्य कारणं किं? तेजः। तस्य कारणं वायुः। तस्य कारणम् आकाशः। एवञ्च परम्परया एतानि सर्वाण्यपि पृथिवीकृते कारणानि भवन्ति। एवञ्च कारणगतगुणाः सर्वेपि कार्यम् अनुधावन्ति। अतः पृथिव्यां पुनः रूप रस गन्ध स्पर्श शब्द इत्यादि सर्वे गुणाः पृथिव्यां वर्तन्ते इत्युक्तम्। वैकारिका अनन्तरं वैकारिकान् मनो जज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वि वह्नीन्द्रोपेन्द्रमित्रकाः। एतत् सर्वं सुस्पष्टम् उच्यते भागवते। एतत् सर्वं वैकारिक अहङ्कारः इति वर्तते। तत्र वैकारिक अहङ्कारात् किं किं जातम् इति इदानीम् उच्यते। इति अत्र इदानीं सृष्टिप्रक्रिया किल, अतः एतत् सर्वम् उच्यते। विशेषस्तु विकुर्वाणात् अम्बसो गन्धवान् अभूत् परान्वयात् रसस्पर्शरूपशब्दगुणान्वितः वैकारिकान् मनो जज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वि वह्नीन्द्रोपेन्द्रमित्रकाः। इदानीम् उच्यते वैकारिक अहङ्कारः इति वर्तते। वैकारिक अहङ्कारेण मनः तथा दश इन्द्रियाभिमानि देवतानां शरीराणि च समुत्पन्नानि। एवञ्च मनः समुत्पन्नं कस्मात्? वैकारिक अहङ्कारात्। तेजसस्तु विकुर्वाणात् इति उक्तं किल। तत्र इदानीं वैकारिक अहङ्कारात् मनः जातम्। अनन्तरं दश इन्द्रियाभिमानी देवताः सन्ति। तादृशदेवतानां शरीराण्यपि वैकारिक अहङ्कारादेव शरीराणि उत्पन्नानि। कस्य
कः इदानीं कस्य कः देवः भवति, कस्य का वा देवता, अभिमानी देवता का इति इदानीम् उच्यते। श्रोत्रं वर्तते, श्रोत्रेन्द्रियः, श्रोत्रेन्द्रियस्य दिक्पालकदेवताः अभिमानिन्यः। ज्ञातं वा? श्रोत्रस्य दिक्पालकदेवताः अभिमानिन्यः। त्वगिन्द्रियस्य पुनः आहङ्कारिकप्राणः अभिमानी भवति। चक्षुषः सूर्यः, जिह्वायाः वरुणः अभिमानी, अनन्तरं घ्राणस्य अश्विनौ, अश्विनौ अभिमानी अभिमानिनी, अपि च वाक् पाणि पाद पायु उपस्थ इति पञ्च कर्मेन्द्रियाणि वर्तन्ते। तत्र वाक् वर्तते, वागिन्द्रियस्य अग्निः अभिमानी देवः, हस्तस्य इन्द्रः अभिमानी देवः, पादस्य उपेन्द्रनामकः हरिः एव अभिमानी देवः। अयं कुत्र वर्तते? पादस्य अङ्गुष्ठमध्ये सः वर्तते। यद्यपि पादाभिमानी इन्द्रपुत्रः यज्ञः भवति, तत्र यज्ञनामकः भवति, तत् जयन्तो भवति, यज्ञः भवति। यज्ञस्य नियामकरूपेण अयं भगवान् अङ्गुष्ठमध्ये उपेन्द्रनामकः सन् तत्र तिष्ठति। अपि च पायुः इति वर्तते, पायोः अभिमानी मित्रः, उपस्थायाः अभिमानी दक्षः इति एवं क्रमेण अस्माकं शरीरे यानि दशेन्द्रियाणि भासन्ते तेषाम् इन्द्रियाणां कृते अभिमानी देवताः एवं वर्तन्ते। एतदेव अस्माभिः किं क्रियते? तत्त्वन्यासमात्रकान्यासः इति प्रतिदिनं क्रियते। अस्माभिः तत्त्वन्यासः करणीयः इति वर्तते। तत्त्वन्याससन्दर्भे एतत् सर्वम् उच्यते। कस्य इन्द्रियस्य कः अभिमानी इति प्रतिदिनम् अत्र अस्माभिः उच्यते। ओम पराय शक्त्यात्मने लक्ष्मीनारायणाभ्यं नमः, ओम पराय प्रवृत्त्यात्मने लक्ष्मीनारायणाभ्यं नमः। एवं क्रमेण तत्त्वन्यासः वर्तते। तत्त्वानां न्यासः, अस्माकं देहे एतानि सर्वाण्यपि तत्त्वानि निवसन्ति, अतः तत्तत्स्थानं स्पृष्ट्वा तन्मन्त्रः अस्माभिः वक्तव्यो भवति। तदानीम् एते इन्द्रियाणि सन्ति किल, दशेन्द्रियाणि, तस्य स्पर्शं विधाय तत्र इदानीं श्रोत्रमध्ये दिक्पालकः, दिक्पालदेवताः सन्ति। त्वगिन्द्रिये अहङ्कारिकप्राणः, चक्षुषि सूर्यः। एवं क्रमेण प्रतिदिनम् उच्यते तत्त्वन्यासमन्त्रेषु। तत्त्वन्यासः यदा क्रियते तदानीम् एतदेव उक्तम्। यद्यपि हरिः वर्तते, हरेः जननमपि नास्ति मरणमपि नास्ति, अथापि वैकारिक अहङ्कारात् ये देवाः समुत्पन्नाः, इन्द्रियदेवाः समुत्पन्नाः, तेषां मध्ये एको भूत्वा अयं हरिः पादाङ्गुष्ठमध्ये स्थित्वा सर्वानपि अभिमानी देवान् अयमेव हरिः पालयति। अतः पादयोः मध्ये यद् अङ्गुष्ठं वर्तते तदङ्गुष्ठमध्ये कः तिष्ठति? हरिः वर्तते। कुतो वा हरिः तत्र वर्तते इति चेत् तत्र स्थित्वा अभिमानी देवान् सर्वान् अपि नियामयति, पालयति, पोषयति। कः? अयं हरिः। अतः अङ्गुष्ठमध्ये सः स्थितो वर्तते। अन्यः वर्तते पादाभिमानी, कः? इन्द्रपुत्रः। इन्द्रपुत्रस्य नामधेयं किं? जयन्त इति उच्यते। स एव जयन्तः यज्ञः इत्युच्यते। यज्ञशरीरेपि अयमेव हरिः प्रविश्य तत्र तिष्ठति इत्यादिकम् अत्र उक्तम्। तदेव उच्यते वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत्स्पर्श शब्दवत् तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकं रूपवत्स्पर्शवच्चाम्बो घोषवच्च तदन्वयात् विशेषस्तु विकुर्वाणात् अम्बसो गन्धवानभूत् परान्वयात्
रसस्पर्शरूपशब्दगुणान्वितः वैकारिकान् मनोजज्ञे एतदेव उक्तं वैकारिकान् मनोजज्ञे देवा वैकारिका दश दिग्वात दिग्देवताः वात वात इत्यस्य वायुः अहङ्कारिकप्राणः अर्क इत्यस्य सूर्यः चक्षुषा अभिमानी भवति प्रचेताः प्रचेता वर्णः पाशी इति वर्तते अतः वर्णः भवति जिह्वायाः वर्णः अनन्तरं घ्राणेन्द्रियस्य अश्विनौ अश्विनौ देवते एवं वागीन्द्रियस्य वह्निः अनन्तरं वाक्पाणि हस्तस्य इन्द्रः अपि च उपेन्द्रः इति लिखितम् अत्र हस्तः इन्द्रस्य हस्तस्य इन्द्रः पादस्य पुनः उपेन्द्रः अपि च मित्रनामकः पादस्य अभूत् पादाभिमानी तत्रापि वर्तते अनन्तरं पायुः वर्तते तस्य मित्रः मित्रकाः इति लिखितम् अनन्तरं पुनः उच्यते अनन्तरम् उपस्थायाः पुनः दक्षः इति अभिमानिनाम् उल्लेखनम् अत्र कृतम् घोषवत् इत्यस्य अर्थः कः शब्दवत् इत्यर्थः तदन्वयात् पूर्वपूर्वकारणानाम् अन्वयात् अनुगमात् अत्र पृथिव्यां सर्वे गुणाः विशिष्यन्ते इति विशेषः पृथिवी वैकारिकान् दश देवान् निर्दिशति दिगिति दिक् शब्दवाच्याः देवाः श्रोत्राभिमानिनः वातशब्दवाच्यः प्राणस्तु प्राणस्त्वगभिमानी भवति शब्दवाच्यः प्राणः त्वक् त्वगिन्द्रियस्य अभिमानी कः त्वगिन्द्रियस्य अभिमानी सः अहङ्कारिकप्राणः इति उच्यते अनन्तरं पुनः वदामि तावदेव अर्कः अर्थात् सूर्यः इत्यर्थः चक्षुषः अभिमानी भवति सूर्यः प्रचेताः वरुणः पाशी इति अमरकोशे उक्तम् अतः वरुणः जिह्वेन्द्रियस्य अभिमानी भवति अश्विनौ घ्राण अभिमानिनौ अनन्तरं वह्निः वागभिमानी इन्द्रः हस्ताभिमानी उपेन्द्रः वामनः पादाभिमानी अनन्तरं मित्रः पायुभिमानी एवं तत्र उपस्था इति नैव लिखितं किल भोः उपस्थायाः अभिमानी कः इति चेत् उपस्थायाः अभिमानी भवति कः दक्षः इति उक्तम् उपस्थायाः दक्षः अभिमानी इति उक्तम् अस्माभिः परन्तु अत्र शब्द एव न श्रूयते उपस्था इति पायु इति वर्तते अनन्तरं नास्ति किल इति चेत् अत्र उच्यते मित्रकाः इति लिखितं मित्राः इति न मित्रकाः मित्रका का शब्दस्य दक्ष इत्यर्थः अतः कः नाम दक्षः मेधाभिमानी भवति इति एवञ्च वक्ष्यमाणदशेन्द्रियाभिमानिनः देवाः एव अत्र कथ्यन्ते तत्र उपेन्द्रस्य विष्णु तत्र उपेन्द्रः कः साक्षात् विष्णुरेव कथमिन्द्रियाभिमानिषु मध्ये अयं गणितो भवति इति तदपि प्रमाणेनैव दर्शयति अनाद्यनन्तोऽपीति वैकारिकगुणेषु वैकारिक अहंकार कार्य देहवद इंद्रियाभिमानी देवगणेषु विश्वभग सः सर्वपालकः भवति अयम् अतः तत्र स्थितो वर्तते ननि तर्हि इन्द्रसूनोः यज्ञनाम्नः पाददेवतात्व प्रसिद्धि विरोधः पाददेवः कः इन्द्रसूनुः यज्ञः इत्युच्यते एवञ्च विरोधः सञ्जातः इति चेत् पाददेव इति अन्यो अर्थात् भगवदेपेक्षया यज्ञः रुद्र तदेव उच्यते रुद्रच्छिन्न यज्ञ अभिमानी भवति अयं यज्ञः यज्ञो नाम अन्यः यज्ञो नाम कः भगवान् एव वर्तते यज्ञसमुत्पन्नः स्वयंभुवस्य पुत्रः यज्ञनामकः भगवान् वर्तते भागवते उच्यते पंचमस्कन्धे सः यज्ञः इति न अत्र भगवदन्यः अयं भगवदपेक्षया यज्ञो नाम रुद्रच्छिन्न यज्ञाभिमानी रुद्रेण दक्षयज्ञः नाशितः
तादृशयज्ञस्य अभिमानी भवति कश्चन यज्ञ इति नामधेयः देवः सः। तर्हि उपेन्द्रस्य किं कृत्यं? यतः येन सोऽः अत्र गणे अवतीर्णः इत्यतः तं प्रविश्य इति। अतः सर्वान् प्रविश्य अयम् उपेन्द्रः किं करोति? सर्वेषां शक्तिं ददाति, नियमयति सः। तदेव उक्तम्। अनाद्यनन्तोऽपि हरिः वैकारिकगुणे गणेश्वरः अवतीर्णः पदाङ्गुष्ठमध्यास्ते विश्वभुग्विभुः पाददेवस्तु यज्ञः अन्यस्तं प्रविश्य हरिः स्वयं सर्वं विदारयन् देहे वर्तते अनन्तशक्तिधृक्। सर्वं विदारयन् देहे सः वर्तते। कुतः? सः अनन्तशक्तिधृक्, अनन्तशक्तिमान् वर्तते हरिः। अतएव पादाङ्गुष्ठमध्ये यज्ञस्य अन्तः अपि स्थित्वा सर्वान् अभिमानिदेवान् अयमेव पोषयति, रक्षयति, पालयति, नियामयति इति ज्ञातव्यम् इति उच्यते। अनन्तरं तैजसात्तु विकुर्वाणादि इन्द्रियाणि दशा भवन् ज्ञानशक्तिक्रियाशक्तिर्बुद्धिप्राणस्तु तैजसः। इदानीम् एतत् उच्यते। हरये नमः। पुनः अन्यः पाठः भवति 7:30। हरये नमः। कदा भवति? इदानीमेव 7:30 to 8 o'clock। स्मृतिमुक्तावली। भवतः पाठः। अस्तु अस्तु। परन्तु श्वः भागवतं भवति अथवा अन्यं? भागवतं भवितुं शक्यते। यतोहि सोमवासरे ततश्च एवम्। अतः श्वः भागवतं भवति। श्वः भविष्यति। भवति। अस्तु अस्तु। हरये नमः। धन्यवादः।